ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिम् द्वन्द्वातीतं गगनसदृशं तत् dù Ekam nityam Vimalamachalam Sarvadhi Sakshi Bhutam chịu गुरुं तं नमामि श्रीरामकृष्णः राधाकान्तदेवालये यदा आभरणचौर्यम् अभवत् तदा मथुरबाबुः अवदत् हे भगवन्

सर्वं श्रुतवान् पश्चात् तम् अहम् अवदं कृपया तं विचारं त्यज त्वं मह्यं भूदानं करोषि चेत् तत् मह्यं महतीं विपत्तिम् आनयति इति अधरसेनः भवान् इव त्यागी कः भवति శ్రీరామకృష్ణ భగవదర్థం సర్వస్య త్యాగం కృతవంత త్యాగిన నిశ్చయన సార్ ఎనుష్య స్వంపత్తే త్యాగం కరోతి తదా జనా విష పరంటు జనై अज्ञाताः त्यागिनः अपि सन्ति इत्यपि सत्यम् अधरसेनः आम् कल्कत्तायां तादृशम् एकम् अहं जानामि सः देवेन्द्रनाथठाकुरः श्रीरामकृष्णः सर्वस्य त्यागं कृतवान् यथार्थसंन्यासीभक्तः गृहस्थभक्तः च अनयोः महान् भेदः वर्तते भक्तः मधुमक्षिका इव मधुमक्षिका केवलं पुष्पाणाम् उपरि उपविशति सा पुष्परसात् ऋते अन्यत् किमपि न सेवते तथा एव यथार्थसंन्यासीभक्तः भक्तः ऋते अन्यत् किमपि न इच्छति किन्तु भक्तः साधारणमक्षिका इव साधारणमक्षिका मधुरखाद्यानाम् उपरि अपि उपविशति व्रणानाम् उपरि अपि उपविशति तथा एव संसारीभक्तः अस्मिन् निमेषे भगवद्भावभरितः भवति अनन्तरनिमेषे कामकाञ्चनाभ्यां मत्तः भवति यथार्थ त्यागी भक्तः चातक पक्षी इव चातकः स्वाती वृष्टे हे जलात रिते अन्यत किमपि जलम न पिबति समुद्रादिषु प्रभुतम् जलम् अस्ति चेदपि दपि सहा तत् नैवस पुरुषति तथा एव त्यागीभक्तः भगवतः ऋते अन्यत् किमपि न सेवते अधरसेनः चैतन्यदेवः अपि प्रापञ्चिकसुखानि अनुभूतवान् किल श्रीरामकृष्णः साश्चर्यं किम् तेन अनुभूतप्रापञ्चिकसुखं किम् अधरसेनः पाण्डित्यगौरवादिकं श्रीरामकृष्णः अन्ये तस्मै गौरवं दत्तवन्तः परन्तु सः तत् गौरवं महत् इति न भावितवान् त्वया निरञ्जनादिभिः च मह्यं गौरवं दीयते किन्तु तत् गौरवम् एव महत् इति अहं न भावयामि